पुरहर यत्पुरुषे न देवा यद्यमतनमता वसमतो अस्य सीरा जुन्न बृष्महितम शरद दवि हि सप्तात्यासन परिदया सस्त्र देवा यदज्ञं हा अवध्यं पुरुषं पशुं

ब्राह्मणो अस्य मुखमासीत बाहुराजन्यः कृतः तदस्य यद्वैश्व्यः पद्याघं रुद्रो अजायत चंद्रमा मनसो जातः चक्षुस्सूर्यो अजायत मुखाद्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसदंतरिक्षं त्रिष्टोदस्यमवर्तत पद्भ्यां भोगत्रिशोषोत्रात् तत् तथा लोकागम् अकल्पयन् वेदाहमे तम् पुरुषम् महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य वीरः नामानि कृत्वा अविवदन् यदास्ते एधातापुरस्ताद्यमुजहारश्शक्रः प्रविद्वान् प्रतिश्चतस्रः तमेवम् विद्वान् इह भवती नान्यः पन्तायनाय विद्यते यज्ञेन यज्ञेवयन्तु देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमान् सच्चन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतकृतिवैरसा आच्च विश्वकर्मणसमवर्ततादिं तस्य त्वष्टाविदसद्रूपमेतिं तत्पुरुषस्य विषमाजानमग्रे वेदाहमेन्तं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेव विद्वानवृधय नान्यः पन्ता विद्यतेऽनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां वमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये एरुचं भ्रामं जनयन्तः देवा अग्रत्तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्मशे ष ते लक्ष्मीश पत्नों अहोरात्रे पाश्वे